शेषविभूषणमीडे शेषाशेषार्थलाभाय दातुं सकलमभीष्टं फलमीष्टे यत्कृपादृष्टिः। तत्र इदानीं परिवादिनी पुराणप्रशस्ति इत्यादि नाम तत्र तस्मिन् खण्डे त्रयं वर्तन्ते। तथापि मया तु अत्र परिवादिनी ग्रन्थे एव नाम काव्ये एव बहूनि तत्र उपलक्षितानि स्थलानि, तस्मात् परिवादिनी काव्यस्य विविधदृष्ट्या परिशीलनं पर्यालोचनम् इति वा यथा कथञ्चित् अस्माभिः तत्र शीर्षकः वक्तुं शक्यते। अतः सम्प्रति मया किं क्रियते, यद्यपि 50 प्रयोगाः मया दृष्टाः, तत्रापि केवलं तत्र 3-4 स्थलानि स्वीकृत्य इदानीं मया यथासमयं प्रतिपाद्यते, तदर्थं भवतां सर्वेषाम् अनुमतिं याचे। तत्र महाकवीनां श्रीभाष्यं विजयसारथी महाशयानां कृतिसारस्वत उत्सवाख्ये राष्ट्रीय संगोष्ठीरूप कार्यक्रमे अस्मिन् परिवादिनी इत्याख्यां कृतिम् आधृत्य तस्याः कृतेः विविधदृष्ट्या नाम पाणिनीयदृष्ट्या वा अद्वैतवेदान्तमतरीत्या वा अन्येषां मतेन वा पर्यालोचनमत्र मया विधीयते। तत्र यतोहि न केवलम् अत्र यदा पुनः पुनः एतत् काव्यं नाम अस्य काव्यस्य प्रशस्तिः तथा वक्तुं शक्यते, यदा पठामः सामान्येन तत्र काव्यमिदम् अतीव सुलभं भाति यदा पठामः, परन्तु पुनः पुनः पठनेन तथा आयाति मनसि, इत्युक्ते अत्र बहवः विषयाः तत्र अस्माकं मनसि आन्दोलयन्ति। कथम् इत्युक्ते इदानीं तत्र न केवलं व्याकरणप्रयोगाः एव विशिष्य वर्तन्ते, तद्धितादिप्रयोगाः, परन्तु अलङ्कारशास्त्रदृष्ट्या वा प्रासस्य प्रयोगः महान् वर्तते। अत्र उपनिषद् वेदान्त सांख्य शैव मत निदर्शन परतया अपि अत्र बहुत्र तथा लक्ष्यते। धर्मशास्त्रदृष्ट्या वा नीतिशास्त्रदृष्ट्या वा लोकव्यवहारदृष्ट्या अपि अत्र बहुधा विवेचनम् अस्माभिः कर्तुं शक्यते इति मनीषया परिवादिनी काव्यस्य सम्प्रति विविधदृष्ट्या पर्यालोचनम् इति विषयः भवेदिति मनीषया मया अत्र प्रस्तूयते। तत्र आदौ यतः शाब्दिकोऽहं तथैव मया प्रतिज्ञातमासीत् नाम प्रयोगदृष्ट्या पाणिनीयदृष्ट्या परिशीलनं कर्तव्यम् इति हेतोः परिवादिनी इति संज्ञा या वर्तते तस्याः विषये आदौ आलोचनीयम्। अस्याः कृतेः परिवादिनी इति संज्ञा कथम् इत्युक्ते तत्र 15 श्लोकादारभ्य 22 श्लोकपर्यन्तम् अत्र भक्तः यः भवति नाम कविः वा अथवा जनसामान्यः यः कविना अभिलक्षितः अत्र सः तावत् परिवादं करोति। परिवादो नाम कंप्लेंट इति उच्यते। तर्हि अभियोक्ता सः भवति वस्तुतः। तर्हि निमज्जितो मे भवाम्बुराशो करावलम्बं प्रदेहि बन्धो उपेक्षसे किं स्मरन्तमवितुं विषण्णमेनं महेशनूनम् उपेक्षयालं परीक्षसे मां विवेकहीने परीक्षया किं निरीक्षणन्ते करोमि नितराम् अपेक्षमाणं समीक्षसे किम् इत्यादि रीत्या बहुधा परिवादं करोति महेशं प्रति भक्तः। तर्हि अत्र परिवादिनी इति व्याख्या नाम संज्ञाया वर्तते तद्रीत्या संगच्छते वा इति व्याकरणदृष्ट्या आलोचनीयम्। तर्हि परिपूर्वकात् वद वक्तायां वाचि इति धातोः इत्यस्मात् धातोः यदा सुप्यजातो निनिस्ताच्छिल्ये इति तच्छिलार्थे निणिक् प्रत्ययः क्रियते तदा परिवादिनी इति शब्दः निष्पद्यते। ततः नान्तत्वात् स्त्रीत्वविवक्षायां नीप् क्रियते। नीपि कृते नाम परिवादिनी कृतिः इति वा नाम अस्यां कृतौ तत्र परिवाद एव वर्तते। बहुधा शीलः नाम स्वभाव एव अस्याः कृतेः इति यदि उच्येत तर्हि एषा यौगिकी व्युत्पत्तिः अत्र कथञ्चित् कुत्रचित् संगच्छते, परन्तु सर्वत्र तथा वक्तुं न शक्यते। कारणं किम् इत्युक्ते क्वचित् स्थलेषु भक्तः अतीव तत्र तादात्म्यवृत्त्या भगवन्तं दूषयति, किं नाम माम उपेक्षते इत्यादि रीत्या, परन्तु अन्यत्र सर्वत्र तस्य स्तुतिरेव वर्तते इति हेतोः परिवादिनी इत्यस्य यदा कोशादिषु वयं परिशीलयामः तर्हि परिवादिनी इति सप्ततन्त्रिभिः युता या वीणा भवति नारदमुनेः सा भवति। तर्हि परिवादिनी इति रूढ्या सा संज्ञा भवति। तर्हि अत्र कथं तत् भवति इत्युक्ते प्रकृते तावत् यथा तत्र अमरकोशे उक्तं वीणा तु वल्लकी विपञ्चिसा तु तन्त्रीभिः सप्तभिः परिवादिनी। एतदुद्धृत्य तत्र कालिदासप्रयोगोऽपि वर्तते भ्रमरैः कुसुमानुसारिभिः परिकीर्णा परिवादिनी मुनेः। तत्रापि तत्र नाम नारदमुनेरेव तत्र वीणायाः विषये वर्तते रघुवंशे 8म सर्गे। एवं शिशुपालवधेऽपि मधुकरैरपवादकरैरिव स्मृतिभुव पथिका हरिणा इव कलतया वचसः परिवादिनी स्वरजिता रजिता वशमाययुः इति शिशुपालवधे 6 सर्गेऽपि अयं प्रयोगः लक्ष्यते। तस्मात् परिवादिनी इति या संज्ञा वर्तते तया संज्ञा नाम नारदमुनेः या वीणा वर्तते सैव वीणा
शब्दगुम्फैः अत्र कविना नाम अत्र रचिता तया तत्र महेश्वरस्य तत्र परमब्रह्मणः स्तुतिरेव अत्र विधीयते इति। परमब्रह्मणः इति मया किमर्थम् उच्यते इत्युक्ते बहुत्र तथा प्रयोगाः लक्ष्यन्ते, तथा दृष्टान्तः वर्तते अत्र काव्ये, येन अद्वैतपरतया यद् ब्रह्म तत्र व्याख्यातं तादृशरीत्या अत्र लक्ष्यते इति हेतोः शिवस्य तादृशी स्तुतिः अत्र वर्तते। तया वीणया यथा निनादः भवति, नाम इदानीं वीणानिनादेन यादृशी झङ्कृतिः अस्माकं हृदये समुत्पद्यते, तथा अस्य काव्यस्य पठनेन पुनः पुनः पाठं पाठं स्मारं स्मारम् अस्माकं हृदयेऽपि तादृशभावः जायते यथा अत्र वीणानिनादः वर्तते इत्यादि रीत्या शब्दगुम्फः अत्र विचित्र नाम प्रयोगधर्मता धर्मिता विलक्षणा च वर्तते कवेः इति हेतोः प्रकृते तावत् अत्र वीणा इति नाम नारदमुनेः या वीणा वर्तते परिवादिनी सा संज्ञा अत्र संगच्छते इत्येव तत्र युक्तम् इति भाति। तत्र यौगिकी व्युत्पत्तिः रूढी व्युत्पत्तिः इति उभयतापि अस्माभिः परिशीलितं। ततः प्रथमः श्लोकः भवति महेश शंभो महेश शंभो महेश हर हर महेश शंभो त्रिलोकनायक हर हर शंभो जगन्नियामक हर हर शंभो इति। अत्रापि सूक्ष्मतया पश्यामश्चेत् तत्र यतो हि मंगलं सर्वोपि जनः आचरति, समाप्तिकामो मंगलम् आचरेत् इति, तर्हि कविनापि अत्र महेशस्य तावत् स्मरणं क्रियते। तर्हि कीदृशं मंगलाचरणम् अत्र विद्यते, यतो हि तत्र मंगलस्य त्रैविध्यं भवति, वस्तुनिर्देशात्मकः, आशीर्वादात्मकः, अनन्तरं तत्र नमस्कारात्मकश्च। तर्हि अत्र तावत् उभयतः अस्माभिः वक्तुं शक्यते, नाम कवेः स्व आराध्य इष्टदेवता महेशः भवति इति हेतोः तस्य त्रिलोकनायकत्वेन जगन्नियामकत्वेन तं स्मरन् मङ्गलम् आचरति कविः अत्र। तर्हि परिवादिन्याख्ये काव्ये स एव स्तुत्यः इति हेतोः वस्तुनिर्देशात्मकः इत्यपि वक्तुं शक्यते, यतो हि सर्वत्र श्लोकेषु तस्यैव वर्णनम् अस्ति इति तस्य विषयत्वं निर्दिष्टं भवति। तथा अत्र च अन्यदेकं तत्र पक्षद्वयम् अस्माभिः समालोच्यते, नाम उद्भावित आकाङ्क्षया। नाम एकं तु हर हर इति उभयं नाम द्वेधा प्रयुक्तमस्ति, महेश शंभो महेश शंभो महेश हर हर महेश शंभो इति। तर्हि हर हर इति हरशब्देन महेशः उच्यते। तर्हि अन्यत्र तावत् महेश शब्दः वर्तते नाम शिवः इति, अनन्तरं शंभोः इति सम्बोधनानन्तरं सर्वमपि पदमस्ति। तर्हि हर हर इति द्वेधा किमर्थं प्रयुक्तं तदेकं भवति। तर्हि हर इति तिङन्तं वा एकं, हर इति सुबन्तम् इत्युक्ते शिवपरतया अस्ति वा इति उभयतापि वक्तुं शक्यते। तर्हि अत्र प्रथमः प्रश्नः भवति, यदि हर हर इत्यत्र प्रथमः हर शब्दः यदि शिववाचकः चिन्ता नास्ति सम्बोधनान्त, यदा तत्र तिङन्ततया द्वितीयः स्वीक्रियते तर्हि एकं क्रियापदं तत्र वर्तते हर इति। तर्हि हर इति क्रियापदम् इति शिवस्य सम्बोधनान्तस्य द्विपाठः कथम् इत्युक्ते, क्रियापदं यदि तत् स्यात् तर्हि हरणक्रियायां कर्मत्वेन अन्वयाय कल्मष काम क्रोधादि दोषाणाम् अपनयन पूर्वक लोकबन्धादीनाम् अध्याहारः कार्यः कर्मत्वेन। नाम किं हरति शिवः इत्युक्ते अस्माकं काम क्रोधादि लोभ मोहादि इत्यादि ये षडरयः वर्तन्ते तेषां हरणं करोति। अनन्तरम् अस्माकं कल्मषादिकं यद्यद् वर्तते तस्य सर्वस्यापि हरणेन लोकबन्धं विमुच्य तत्र एकीकरोति इति एतादृशरीत्या कर्मत्वेन तत्र अन्वयः वक्तव्यः यदि हर इति क्रियापदत्वेन स्वीक्रियते। तथा सति किञ्चित् गौरवं भवति एतादृश व्याख्याने, तर्हि किं कर्तव्यम्? अतः एतादृश गौरवं यदि मन्येत तर्हि हर इति शिवपदस्य सम्बोधनान्तस्य द्विः पाठः इति उच्यताम्। तथा सति किं भवति, महेश शंभो इत्यादि तत्रापि द्विः प्रयुक्तं खलु, तद्वत् अत्रापि हर हर इति प्रयुक्तम् इति उच्यताम्, समस्या नास्ति। तेन किं भवति, परन्तु अत्र पक्षे नमस्तुभ्यम् इत्यतु अध्याहार्यमेव, यतो हि क्रिया कापि नास्ति। तथापि तत्र किं भवति, अस्मिन् पक्षे लाघवम् अस्ति, नमस्तुभ्यं महेश शंभो नमस्तुभ्यम् इत्यादि रीत्या। तर्हि नमस्कारात्मकं मङ्गलम् इदं वर्तते इत्यपि वक्तुं शक्यते। फलं तु तुल्यं, फलं तुल्यम् इत्युक्ते इदानीं स्वाभीष्टमुक्तिरूप फलप्राप्तये स्वइष्टदेवता नमस्कारात्मकं मङ्गलम् इदं तथैव स्तुत्यत्वेन शिव एव अत्र विषयः भवति इति वस्तुनिर्देशात्मकं मङ्गलम् इत्यपि उभयदापि वक्तुं शक्यम् इति प्रथमश्लोके अस्माभिः एवं विवेचयितुं शक्यते व्याकरणदृष्ट्या। ततः षष्ठः श्लोकः भवति, समूलघातं विरोधियूथं निहत्य धीरं जगन्ति रक्षसि तपस्विनामपि मनस्विनां हृदि विभासि विद्युन्मयेन वपुषा। अत्र तावत् पश्यन्तु, अत्र यद्यपि प्रास प्रयोगं पश्यामश्चेत्
तपस्विनां मनस्विनाम् इत्यादि समानध्वनिः तत्र प्रतीयते। तथापि अत्र विलक्षणतया किञ्चित् इदानीं समूलघात इति प्रयोगः वर्तते। तर्हि समूलघातं विरोधियुतं, तत्र समूलघात इति प्रयोगेन कवेः कियत् पाण्डित्यं नाम गभीरपाण्डित्यं व्याकरणशास्त्रे वर्तते इत्यपि वक्तुं शक्यते। कुतः इत्युक्ते व्याकरणशास्त्रे कूलङ्कषम् अध्ययनं कविना कृतं वर्तते। यतोहि समूलाकृतजीवेषु हन्क्रयग्रहः इति सूत्रमेकं पाणिनिसूत्रं वर्तते। तत्र समूलादिषु कर्मसु उपपदेषु हन्क्रयग्रह एभ्यः नमूलं विदधाति तत्सूत्रम्। तत्र आद्यम् उदाहरणमेव भवति समूलघातं हन्ति इति कौमुद्यां स्पष्टं निर्दिष्टम्। तर्हि कविना पश्यन्तु तत्र तेन सूत्रेण यत् रूपं यदुदाहरणं तत्र वर्तते तदेव स्वीकृत्य श्लोके तत् सन्निविष्टं तत्पदम्। अतः तत्र वर्तमानं तर्हि विरोधियूथं समूलमेव विनाशयति इत्यर्थकं पदं तत्र आनेतुं तत्र इदानीं समूलघात इति प्रयोगः कवेः व्याकरणवैशिष्ट्यं नाम व्याकरणे गभीरपाण्डित्यं द्योतयति इति समूलघात इति विषये उच्यते। ततः तपस्विनां मनस्विनाम् एतत् सर्वं तावत् तद्धितप्रयोगाः भवन्ति, तद्विषये अग्रे इतोपि वक्ष्यते कथं तत्र तद्धितप्रयोगेषु पाण्डित्यम् अस्ति, कथं तस्य महिमा वर्तते इत्यादिकम्। अतः तपस्विनां मनस्विनाम् इत्यादिना प्रासोऽपि अत्र प्रदर्शितः। वस्तुतः प्रासपूर्णं काव्यमिदं भवति, तत्र बहुत्र तत्र तथैव ध्वनिः वर्तते। अतः अस्य यदा इदं काव्यं यदा गेयं भवति तदानीम् आनन्दोऽपि तत्र आनन्दातिरेकः एव भवति। समानतया तत्र ध्वनिः तत्र यथा झङ्कृतिः जायते तद्रीत्या अस्माभिः वक्तुं शक्यते। अतः यथा तत्र अन्यत्रापि गजासुरारे पुरासुरारे हतामरारे इत्यादि रीत्या तत्र प्रयोगानां बाहुल्यं तत्र वर्तते एव। ततः पश्यन्तु 12 श्लोके पुराणपूरुषम् अनादिनिधनं जगन्निदानं जगन्निधानम् अशेष सुषमा निषेव्यमानं स्तुवे भवन्तं सदा महेशम् इति। अत्र एकस्मिन्नेव श्लोके बहुविधविशेषाः वर्तन्ते। यथा तत्र प्रथमं नाम तेन तावत् बहुविधविशेषाः इत्युक्ते सामान्य लघुभूते श्लोके एतादृशविशेषाः सन्ति इत्यनेन कवेः अनितरसाधारणप्रतिभा तत्र द्योत्यते। कथं पश्यन्तु, पुराणपुरुषस्य अनादिनिधनस्य परब्रह्मणः जगन्निदानात्मिका जगन्निधानात्मिका च शक्तिः वर्तते इति अत्र वर्णितं। तेन कवेः अद्वैतवेदान्तेऽपि सम्यक् गतिर्वर्तते इति ध्वन्यते। अनादिनिधनशब्देन तु उत्पत्तिविनाशरहितं परब्रह्म एव तत्र व्याख्यायते। तस्य तावत् मूलं तथा यदा पश्यामः अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इति। एतादृश अनादिनिधनं नाम उत्पत्तिविनाशरहितं न विद्यते आदिः न विद्यते आदिः यस्य अनन्तरं आदिश्च नाम अनादिनिधनं न विद्यते निधनम् इति नया तावत् उभयतापि तत्र समासः वक्तुं शक्यते। एतादृशी व्याख्या तत्र बहुत्र वर्तते इति हेतोः तत्सर्वम् अत्र मया न सङ्गृहीतं, विषयपल्लवनं भवति इति। अतः वाक्यपदीय ब्रह्मकाण्डे तत्सर्वं वर्तते। इदानीं जगन्निदानशब्दः वर्तते खलु, तत्र किञ्चित् विशेषः लक्ष्यते। तत्र निदानशब्देन प्रथमं कारणम् इति स्वीक्रियते, प्रथमः हेतुः इति तथा प्रयोगाः दृश्यन्ते। तेन परिणामवादेव विवर्तवादेव जगतः प्रथमं कारणं नाम उपादानं वा निमित्तं वा। उपादानकारणं नाम तत्र ये उपादानकारणत्वेन ब्रह्म इति जगतः कारणं भवति इति मन्यन्ते, निमित्तकारणं वा इति कथञ्चिदपि वा स्वीक्रियतां। तत्र प्रथमं कारणम् इति दृष्ट्या तत्र कविना इदं तत्र जगन्निदानम् इति शब्दः अत्र प्रयुक्तः। निदानशब्दस्य प्रथमकारणे शक्तता याः तत्र कथं तत्र भवति इत्युक्ते रघुवंशे तद्वर्णिता वर्तते सा शक्तता। निदानमिक्ष्वाकुकुलस्य सन्ततेः इति तृतीय सर्गे आगच्छति। तत्र निदानशब्दः प्रथमकारणत्वेन तत्र विवृतः। एवमेव शिशुपालवधेऽपि अयथा बलमारम्भो निदानं क्षयसम्पदः इत्यादि रीत्या द्वितीय सर्गे तत्र कश्चन प्रयोगः वर्तते। तेन अत्र प्रथमकारणत्वेन निदानशब्दः वर्तते। तर्हि मुख्यकारणं निदानशब्दः मुख्यकारणं प्रथमकारणमिति। तथा सति कोशादिषु निदानशब्देन नाम तर्हि इदानीं जगतः निदानं नाम उपादानं वा अथवा निमित्तं वा यथा कथञ्चित् स्वीक्रियताम्। ततः कोशादिषु निदानशब्देन समाप्तिः इत्यर्थोऽपि लक्ष्यते। तर्हि इत्यर्थः लक्ष्यते चेत् परब्रह्मरूपेण परब्रह्मतया कथं तद् व्याख्यायते इत्युक्ते जगतः समाप्तिः नाम निदानं जगन्निदानम् इति खलु। जगतः समाप्तिः नाम लयः यस्मिन् इत्यनेनापि महेशस्य तत्र परब्रह्मतया व्याख्यानम् अत्र सुगमं वर्तते इति। एवमेव जगन्निधानशब्दः निधानशब्देन आश्रयः इत्युच्यते। तर्हि जगतः आश्रयत्वं
च परब्रह्मण एव भवति इति तस्यैव सृष्टिस्थितिलयकारणत्वात् इति शब्दद्वयेन जगतः सृष्टिस्थितिलय इति त्रयमपि वर्णितं। शब्दद्वयं वर्तते, परन्तु ब्रह्मणः जगतः सृष्टिस्थितिलयत्वम् इति यथा त्रिविधं यदस्ति तत्त्रयमपि नाम शब्दद्वयेनैव वर्णितमिति नाम विलक्षणा प्रतिभा अत्र कवेः वर्तते। एवञ्च जगतः आश्रयः स्थितिः यस्य तत् जगन्निधानम् इत्येतत् परतया अपि अस्माभिः महेश एव अत्र ब्रह्मशब्देन इति प्रतिपिपादयिष्या तत्र कवेः वर्तते इति स्पष्टमेव इति अद्वैतपरिपाटिदर्शनम् अत्र वर्तते। परन्तु इदानीं व्याकरणदृष्ट्या किञ्चित् समवलोकनीयम्। उत्तरार्धे नाम उत्तरपादे अशेष सुषमा निषेव्यमाणम् इति पदमत्र वर्तते। तत्र समासे काचित् समस्या भवति। कथम् इत्युक्ते अशेष सुषमा निषेव्यमाणम् इति पदमत्र कविना प्रायुञ्जी तत्र त्रयः शब्दाः सन्ति। अशेष इति शब्दः, सुषमा इति, निषेव्यमाणम् इति च। तत्र सुषमा शब्दे तावत् प्रादिबहुव्रीहिः भवति, नाम सुष्ठु समं सर्वं यस्मादिति। ततः स्त्रीत्वविवक्षातः सुषमा शब्देन परमसौन्दर्यं परमकान्तिः इति उच्यते। तत्तावत् परब्रह्मणि एव सङ्गच्छते इति तथा। अस्तु, ततः अशेषा सुषमा यस्य इति बहुव्रीहिः उच्यते। तर्हि अशेषा सुषमा नाम अप्रतिमा कान्तिः यस्य वर्तते तत्र न किञ्चित् शेषः इति तादृशरीत्या बहुव्रीहिणा महेशस्य तद्विशेषणं भवितुम् अर्हति। परन्तु तत् एवम् उच्यते। तर्हि अशेष सुषमः इति शब्दः निष्पद्यते। अस्तु, तत् पुनः कथम् इति कथयामः। ततः परं निषेव्यमाणम् इति द्वितीयान्तं पदं तत्र अस्ति। तर्हि तत्र तावत् निपूर्वात् शेवृसेवने इत्यस्मात् धातोः शानचि कर्मणि सार्वधातुके यकि नत्वे च कृते निषेव्यमाण इति पदं निष्पद्यते। ततः द्वितीयान्तं रूपम् इदं भवति। अस्तु, तत्र नि इति नेरन्तर्यार्थकः वर्तते। तेन नेरन्तर्येण सेव्यमानः इत्यर्थः लभ्यते। निपूर्वात् शेवृधातुः तत्र नेरन्तर्यसेवनम् इति अर्थे वर्तते इति अन्यत्रापि यथा विदुरनीतो तत्र प्रसिद्धं निषेवते प्रशस्तानि निन्दितानि न सेवते अनास्तिक श्रद्धान एतत् पंडितलक्षणम् इति विदुरनीतो कस्मिंश्चित् श्लोके एवं प्रयुक्तं। तत्र किमस्ति इत्युक्ते निषेवते इत्यनेन निरन्तर्येण सेव्यते इत्यर्थः आयाति निपूर्वकसेवधातोः। तत्र षत्वविषये तावत् व्याकरणदृष्ट्या परिनिविभ्य सेवसित सैसिउ सह सुटुस्तुन् स्वञ्जाम् इति सूत्रेण षत्वं विधीयते इति तत्र सर्वं सुस्थम्। अत्र समस्या कापि नास्ति। परन्तु समास विषये काचित् समस्या आगच्छति। यदा अशेष सुषम इति शब्दस्य निषेव्यमाण इति शब्देन यदा समासः क्रियते तर्हि अशेष सुषम निषेव्यमाणम् इति भवेत्। कविना तु अशेष सुषमा निषेव्यमाणम् इति प्रयुक्तं। तर्हि तत् कथम् इति तत्र समस्या वर्तते। यतोहि सुषमा इत्यत्र प्रागुक्तं प्रादिबहुव्रीहि वर्तते। तर्हि अशेष सुषमा यस्य इति यदुक्तं तत्र महेशस्य अन्यपदार्थतया अशेष सुषमा इति यदा भवति तदा तस्य च निषेव्यमाण पदेन कर्मधारयः क्रियते चेत् अशेष सुषम निषेव्यमाण इति स्यात्। तर्हि इदानीं कविना यथा प्रयुक्तम् अशेष सुषमा निषेव्यमाणमिति तत् कथं संगच्छते। यदि छन्दोमर्यादया दीर्घघटितः प्रयोगः इत्युच्यते चेत् तदानीं दोषः एव। नाम तत्र समासः कथं नाम आकार दीर्घः इति कथं स्यात्। यदि दीर्घघटितप्रयोगः एव इष्टः तत्र दीर्घा मात्रा भवेत् इत्युक्ते अशेष सुषमं निषेव्यमाणम् इत्यपि वक्तुं शक्यमासीत्। किमर्थं कविना अशेष सुषमा निषेव्यमाणम् इत्येव प्रयुक्तम् इति चेत् यदि तस्य प्रयोगस्य अस्माभिः साधुत्वं विवेचनीयं तर्हि एवं रूपेण अस्माभिः वक्तव्यम्। आङ् मध्येन तत्र अस्माभिः समासः वक्तव्यः विग्रहोवाच्य। कथम् आदौ तावत् अशेष सुषम इति शब्दस्तु निष्पन्नः। ततः आसमन्तात् नाम सर्वस्मादपि विधानात् सकल प्रकारेण निषेव्यमानः नेरन्तर्येण सेव्यमानः इति अस्माभिः विवक्षा कार्यम्। तर्हि आसमन्तात् निषेव्यमानः आङ् इति यदा प्रयुज्यते तदानीम् आनिषेव्यमानः इति भवति। ततः अशेष सुषुमश्च असौ आनिषेव्यमानः अशेष सुषुमा निषेव्यमानः इति रूपं तत्र एतादृश विग्रहेण अस्माभिः तस्य साधुत्वं एतादृश प्रयोगस्य साधुत्वं वक्तुं शक्यते। अतः तत्र न काचित् अनुपपत्तिः। अतः कवेः प्रयोगः अत्र साधुरेव इत्यपि वक्तुं शक्यते। ततः अग्रिम नाम 13 श्लोके स एव जनिमा स एव मरिमा गरिमा स एव भरिमा स एव हरिमा अवेत्य सुतरामपीह मूढा असद्विचारेर्नयन्ति कालम् इति
अत्र तावत् प्रकृतश्लोके नाम मया पूर्वमपि तत्र निवेदितं नाम किम् इत्युक्ते अत्र तद्धितप्रयोगाणां बाहुल्यं वर्तते। तर्हि अत्र जनिमा गरिमा भरिमा हरिमा इत्येतादृशरीत्या अन्यत्रापि श्लोकेषु अणिमा महिमा लघिमा इति एते प्रयोगाः तत्र सन्ति। तर्हि एतादृशशब्दानाम् अलङ्कारदृष्ट्या तु प्रासेतात्पर्यम् इति वक्तुं शक्यते चेदपि किंचित् वैशिष्ट्यम् अत्र यतोहि तद्धितप्रयोगाः इमे सन्ति इति हेतोः व्याकरणदृष्ट्या किंचित् वैलक्षण्यं कवेः अत्र प्रतिपादयितुं शक्यम्। यतोहि तत्र काचित् प्रसिद्धा उक्तिः वर्तते, तद्धितमूढाः वैयाकरणाः। तर्हि तद्धितमूढाः वैयाकरणाः इत्यस्य कथं तत्र तात्पर्यं कुत्र पर्यवसानम् इत्युक्ते अनया उक्त्या तद्धितप्रयोगेषु कुशलानां परमवैयाकरणत्वम् इति उच्यते। सामान्यतया ये वैयाकरणाः ते तद्धितप्रयोगेषु न तथा कुशला भवन्ति इत्युच्यते। एवं जस्ट् उपसंहार तत्र किञ्चित् इतोपि एकः श्लोकः तावदेव। तर्हि तद्धिते मूढाः तद्धितम् ऊढाः इति द्वेधा अत्र वक्तुं शक्यते। तर्हि तद्धिते मूढाः इति उच्यते चेत् तद्धितमूढाः इति भवति। तर्हि तद्धिते मूढाः वैयाकरणाः नाम सामान्यतया वैयाकरणाः भवन्ति तद्धिते मूढाः भवन्ति, प्रयोगान् तथा वक्तुं न पारयन्ति। अथवा तद्धितम् ऊढाः, ऊढाः इत्युक्ते वहन्ति इति ऊढाः, तद्धितम् ऊढाः तद्धितप्रयोगान् वहन्ति इति तद्धितमूढाः वैयाकरणाः इति एतादृशरीत्या व्युत्पत्तिः क्रियते। तर्हि प्रकृते श्री भाष्यं विजयसार्थी महाकवीनां तावत् तत्र व्याकरणे महती गतिः इति वैलक्षण्यं नाम तद्धितप्रयोगैः वक्तुं शक्यते। किञ्च इमे दाक्षिणात्याः प्रियतद्धिताः दाक्षिणात्या इति भाष्येऽपि उक्तम्। अतः तद्रीत्यापि तद्धितप्रयोगेषु एतेषां प्रीतिः तत्र नितरां तत्र सुतरां सूपपद्यते इति। तर्हि अत्र एतादृश तद्धितप्रयोगेषु एतेषां नाम कथं पाण्डित्यं वर्तते, प्राशस्त्यमस्ति एव अत्र वैयाकरणानाम्। एवञ्च इमनिच् प्रत्ययान्ताः एते प्रयोगाः अत्र इमैः तत्र इमे तत्र कृतवन्तः। एतादृशरीत्या प्रयोगधर्मिता कथं वर्तते कवेः इति अत्र अभिव्यनक्ति एतादृशप्रयोगाः एव। ततः किञ्चित् एकत्र संशयः भवति अस्मिन् श्लोके, उपसंहारं करोमि अन्तिमं। विभेति मृत्युर्नरो नितान्तं यमो बिभीतं जहाति किं वा अजातमेव स्पृशेन्न शमनोऽप्यजन्मने वा न कोऽपि यतते इत्यस्मिन् श्लोके बिभीतम् इति प्रयोगः वर्तते। वस्तुतः अस्य प्रयोगस्य उपपत्तिरेव नास्ति। कुतः इत्युक्ते बिभीतमिति यद् द्वितीयान्तं पदं यत् प्रयुक्तं तत्र भ्रमोत्पादकं। कुतः ईभि भये इत्यस्मात् धातोः ईतक्तः इति तप्रत्यये कर्तरि कृते सति तस्य तप्रत्ययस्य आर्धातुकत्वात् तत्र द्वित्वादिकं न भवति। यतोहि भी धातोः यदा सार्वधातुकप्रत्ययः भवति चेदेव तत्र द्वित्वादिकं नाम आदौ शप् भवति, शपः श्लू, श्लौ इति द्वित्वं भवति। तर्हि इदानीं तु अत्र सार्वधातुकप्रत्ययः एव नास्ति, तर्हि तदभावात् प्रकृते द्वित्वादिकं तु न भवति श्लौ इति। तर्हि यतोहि शपि सति शपः श्लावेव द्वित्वं भवति, कथमत्र कविना बिभीतम् इति अपप्रयोगः कृतः इति तु न भ्रान्तव्यं। भ्रमोत्पादकत्वं कथम् इत्युक्ते तत् कथयामः। नेदं बिभीतमिति अपि तु विभीतमिति वर्तते। बिभीतमिति नास्ति, विभीतमिति अस्ति। कुतः विशेषेण भीतः नाम विशेषेण यः भीतः वर्तते तं यमः न जहाति इति एतादृशरीत्या अन्वयः वक्तव्यः। तर्हि केचन अत्र आक्षिपेयुः वभयोरभेदः इति, यथा बङ्गदेश इत्यादिषु भवति। तर्हि वभयोरभेदः इत्यनेन अत्र नासङ्गतिः इति तु न च वाच्यं। कुतः देशविशेषे क्वचित् स्थले वकारबकारयोः कृतयोः अर्थाभेदः यदि असंशयश्च यदि तत्र वर्तते तर्हि वकारबकारयोः प्रयोगे कृतेपि चिन्ता नास्ति। परन्तु प्रकृते तादृशस्थले साधुत्वम् अङ्गीकुर्मः। परन्तु यथा तत्र वटु बटु इत्यादि शब्देषु समस्या नास्ति, समानः अर्थः भवति, संशयोऽपि नास्ति। प्रकृते तु बिभीतः इति यदि प्रयुज्यते तर्हि संशये एव उत्पद्यते अत्र द्वित्वं कथं स्यात्, अपाणिनीयप्रयोगः स्यात्। तर्हि यादृशस्य कवेः अस्माभिः तथा तत्र महिमामण्डनं कृतम् इदानीमेव तस्य महिमानं तत्र वर्णयामः, कथं तस्य प्रयोगकौशलमस्ति, सः किम् एतादृश लघुभूते प्रयोगे तत्र किम् अनवधानं करोति वा इति नाक्षेपणीयं। वस्तुतः अत्र टङ्कणप्रयुक्तः दोषः इत्यपि वक्तुं शक्यते। नाम विभीतमिति आसीत् विभीतमिति जातं, टङ्कणदोषः, तत्र टङ्कणकर्तुः दोषः वर्तते न तु कवेः। अन्यथा किं भवति, नैकशास्त्रज्ञानवतः विशिष्टप्रयोगसिद्धहस्तकवेः सामान्यप्रयोगविषयेऽपि भ्रान्तत्वापत्तिः इति एतादृशरीत्या स्यात्। अतः एवं तावत् इतोपि केचन नाम प्रयोगाः वर्तन्ते। इदानीम् अत्रैव अहं विरमामि।
भवताम् आज्ञया बहवः प्रयोगाः ये सन्ति ते मया लिखिताः सन्ति, तेषां विषये सर्वमपि विलिख्य अहं तत्र सम्प्रेषयिष्यामि। नाम सर्वं लिखितम्, एकवारं परिशीलनीयम् इतोपि तावदेव इति। धन्यवादाः भवतां कृते अमुम् अवकाशं कल्पितवन्तः इति। मम स्वास्थ्यवशात् तत्र आगन्तुम् अशक्तोऽहं। कथञ्चित् इदानीं मया महान् आनन्दः नाम अनुभूयते। भवत्सु कथञ्चित् मम इदम् अस्य पत्रस्य विनियोगः जातः इति। अतः पुनः पुनः तत्र प्रणम्य विरमामि अत्रैव।